प्रधानमंत्री नरेंद्र मोदी अद्य वीडियो कॉन्फ्रेंसिंग इति दृश्यश्रव्यपरान्तर्जालीय माध्यमेन प्रधानमंत्री कृषक सम्मान निधि योजनायाः अग्रिमं साहाय्यराशिभागं प्रस्तोष्यति। प्रधानमंत्री नरेंद्र मोदी अद्य सामुद्रिक सुरक्षा संवर्धनं सममेव अन्ताराष्ट्रिय सहयोग आवश्यकता इति विषयोपरि संयुक्त राष्ट्र सुरक्षा परिषदः उच्चस्तरीय चर्चायाः अध्यक्षतां करिष्यति। प्रधानमंत्री एतस्मिन् कार्यक्रमे वीडियो कॉन्फ्रेंसिंग इति दृश्यश्रव्य दिल्ली सर्वकारः श्वः प्रभृति साप्ताहिक आपणानां समुद्घाटनस्य घोषणां कृतवान्। हरियाणायामपि अगस्त मासस्य 23 दिनाङ्कं यावत् जनसञ्चारणोद्देशः प्रवर्तिष्यते। गोवायामपि मासस्य 16 दिनाङ्कं यावत् जनसञ्चारणरोधादेशः प्रवर्तिष्यते। राज्ये अक्टूबर मासं यावत् कोविड टीकाकरण लक्ष्यं निर्धारितम्। भारत इंग्लैंडयोः मध्ये क्रीडामानायां क्रिकेट निकष स्पर्धा श्रृंखलायां प्रथमा स्पर्धा समत्वेन समाप्ता जाता। वर्षाकारणेन सम्पूर्णा स्पर्धा बाधिता अभवत्। अग्रिमा स्पर्धा 12 दिनाङ्कात् समारप्स्यते। अभिवादये, अहमस्मि स्वयंप्रभा। अत्र भवतां स्वागतं डीडी न्यूज़ वार्ता प्रसारणे। अथ वार्ताः विस्तरेण। प्रधानमंत्री नरेंद्र मोदी अद्य वीडियो कॉन्फ्रेंसिंग इति दृश्यश्रव्य परान्तर्जाल माध्यमेन प्रधानमंत्री कृषक सम्मान निधि योजनायाः अग्रिमं साहाय्यराशिभागं प्रस्तोष्यति। देशस्य कृषकेभ्यः केन्द्र प्रशासनं नैकाः योजनाः सञ्चालयन्ति। एतेषु एका महत्वपूर्णा योजना अस्ति प्रधानमंत्री कृषक सम्मान निधि योजना। एतस्यां योजनायां कृषकेभ्यः साहाय्यराशिः प्रदीयते। अद्य प्रधानमंत्री एतद् अन्तर्गत अग्रिमं साहाय्यराशिभागं प्रस्तोष्यति। प्रधानमंत्री कृषक सम्मान निधि योजनान्तर्गतं पात्र लाभार्थी कृषकेभ्यः 6,000 रूप्यकाणां वार्षिक वित्तीय लाभः प्रदीयते। प्रधानमंत्री नरेंद्र मोदी श्वः अन्तर्जालीय माध्यमेन उत्तर प्रदेशस्य महोबायां उज्ज्वला योजनायाः द्वितीय चरणस्य शुभारम्भं करिष्यति। एतत् कार्यक्रमः अन्तर्गतं प्रधानमंत्री मोदी उज्ज्वला योजनायाः लाभार्थिभिः सह संवादं करिष्यति। एतस्मिन् अवसरे प्रधानमंत्री राष्ट्रमपि सम्बोधयिष्यति। योजनान्तर्गतं निर्धन परिवारेभ्यः निःशुल्करूपेण LPG सुविधा केन्द्र प्रशासनेन प्रदीयते। एषा योजना केन्द्र प्रशासनस्य एका महत्वपूर्णा योजना अस्ति, यदन्तर्गतं साम्प्रतं यावत् नैके निर्धन परिवाराः लाभान्विताः अभवन्। प्रधानमंत्री नरेंद्र मोदी अद्य सामुद्रिक सुरक्षा संवर्धनं सममेव अन्ताराष्ट्रिय सहयोग आवश्यकता इति विषयोपरि संयुक्त राष्ट्र सुरक्षा परिषदः उच्चस्तरीय चर्चायाः अध्यक्षतां करिष्यति। प्रधानमंत्री मोदी एतस्मिन् कार्यक्रमे वीडियो कॉन्फ्रेंसिंग इति दृश्यश्रव्यतन्त्र माध्यमेन भागं ग्रहीष्यति। नरेंद्र मोदी एतादृशः प्रथमः प्रधानमन्त्री अस्ति यः संयुक्त राष्ट्र सुरक्षा परिषदः उपवेशनस्य अध्यक्षतां करिष्यति। एतस्मिन् उपवेशने संयुक्त राष्ट्र सुरक्षा परिषदः सदस्य देशानां राष्ट्राध्यक्षाः, प्रशासनिक प्रमुखाः, संयुक्त राष्ट्र प्रमुख क्षेत्रीय संघटनानाम् उच्चस्तरीयाः विशेषज्ञाः अपि भागं ग्रहीष्यन्ति। उपवेशनेन अस्मिन् सामुद्रिक सुरक्षायाः सहयोगस्य विभिन्न पदक्रमान् अभिलक्ष्य चर्चा संभाविता। दिल्ली सर्वकारः श्वः प्रभृति साप्ताहिक आपणानां समुद्घाटनस्य घोषणां कृतवान्। मुख्यमंत्री अरविंद केजरीवालः अद्य वार्ताहरान् सम्बोधयन् कथितवान् यत् राष्ट्रिय राजधान्यां सम्प्रति कोरोना प्रकरणानि सततम् अपचीयन्ते। एतदर्थं राजधान्यां देहल्यां श्वः प्रभृति साप्ताहिक आपणानि अपि समुद्घाटयिष्यन्ते। मुख्यमंत्री अरविंद केजरीवालः कथितवान् यत् एतदन्तर्गतं कोरोना नियमानां अनुपालनम् अपि सर्वैः अवश्यमेव करणीयमिति। दिल्ली आपत् प्रबन्धनस्य अधिकारिणः एतदर्थं दिङ्निर्देशान् प्रसारितवन्तः।
मुख्यमंत्री कथितवान् यत् दिल्ली सर्वकारः एतद् आपणसम्बद्धानां जनानाम् आजीविकां निध्याय चिन्ता तु वर्तते। आजीविका अपि महत्वपूर्णा, सममेव स्वास्थ्यमपि महत्वपूर्णम्। अतः कोरोना नियमानाम् अनुपालनम् अपि सर्वैः अवश्यमेव करणीयम् इति। अवधेयास्पदं यत् कोरोना महामार्याः द्वितीय तरंग कारणेन राष्ट्रिय राजधान्यां सर्वाणि साप्ताहिक आपणानि एप्रिल मासादेव पिहितानि सन्ति। हरियाणायाम् अपि कोविड दिङ्निर्देशानुसारं जनसञ्चरणरोधादेशः वर्धितः। अगस्त मासस्य 23 दिनाङ्कं यावत् जनसञ्चरणरोधादेशः प्रवर्तयिष्यते। गोवायामपि कोविड दिङ्निर्देशानुसारं जनसञ्चरणरोधादेशः वर्धितः। प्रदेशे मासस्य 16 दिनाङ्कं यावत् जनसञ्चरणरोधादेशः प्रवर्तयिष्यते। राज्ये अक्टूबर मासं यावत् कोविड टीकाकरणं लक्ष्यं निर्धारितम्। राष्ट्रीय सूच्यौषधाभियानान्तर्गतं देशे साम्प्रतं यावत् 68,50,00,000 कोरोना प्रतिरोधी सूच्यौषधानि वितरितानि। स्वास्थ्यमिति चापि संवर्ध्य 3.97% संवृत्ता। देशे साम्प्रतं यावत् 68,50,00,000 सूच्यौषधानि जनेभ्यः प्रदत्तानि। स्वास्थ्यं विज्ञापितं यत् गतदिने 55,00,000 जनाः सूच्यौषधं स्वीकृतवन्तः। अपरत्र देशे विगते अहोरात्रावधौ 49,000 महामार्याः नवानि प्रकरणानि पुष्टिं गतानि। अत्रान्तरे भूयोऽपि 9,40,000 रोगपीडिताः स्वस्था जाताः। इत्थं स्वस्थता प्रतिशतता समेध्य 97.39 संवृत्ता। इदानीम् उपचाराधीनानां संख्या 22,000,004 अवशिष्टा अस्ति। गतदिने संक्रमणात् 400 जनाः मृत्युम् उपगताः। भारतीय आयुर्विज्ञान परिषदानुसारं देशे कोरोना परीक्षणानि अपि जवीगत्या प्रवर्तन्ते। गतदिने 18,00,000 कोरोना परीक्षणानि संवृत्तानि। समेत्य देशे साम्प्रतं यावत् 48 कोटितोप्यधिकानि कोरोना परीक्षणानि संवृत्तानि। टोक्यो ओलंपिक प्रतियोगितायाः गतदिवसे समापनं जातम्। एतासु ओलंपिक स्पर्धासु देशस्य नैके क्रीडकैः स्वीय सर्वश्रेष्ठं प्रदर्शनं कृतम्। एतेन स्पष्टं जातं यत् देशे क्रीडाक्षेत्रे नैकाः प्रतिभाः सन्ति। एतस्याः ओलंपिक स्पर्धायाः मुख्या विशेषता आसीत् यत् एताः स्पर्धाः कोरोना महामारी समये समायोजिताः। सफलतायाः नूतन कीर्तिमानानि च स्थापितानि। प्रधानमन्त्री नरेन्द्र मोदी जापान प्रशासनस्य प्रशंसां कृतवान्। ओलंपिक स्पर्धानां सफल आयोजनाय ट्वीट माध्यमेन वर्धापनानि अपि दत्तवान्। प्रधानमन्त्री स्वीय ट्वीट सन्देशे कथितवान् यत् जापान प्रशासनस्य टोक्यो नगरस्य जनानां च ओलंपिक स्पर्धानां सफल आयोजने महत्वपूर्णं योगदानम्। एतदर्थं तेभ्यः सर्वेभ्यः हार्दिक धन्यवादः। टोक्यो ओलंपिक स्पर्धासु भारतीय क्रीडकाः उत्कृष्टं प्रदर्शनं कृतवन्तः। भारतीय दलेन वैश्विकपटले स्वीय प्रदर्शनेन नैकानि पदकानि प्राप्तानि। टोक्यो ओलंपिक प्रतियोगिता भारतीय पक्षतः सर्वश्रेष्ठं सिद्धम्। टोक्यो स्पर्धासु भारतीय क्रीडकाः 7 पदकानि प्राप्तवन्तः। एतेषु पदकेषु 1 स्वर्णपदकं, 2 रजतपदके, 4 कांस्यपदकानि च सम्मिलितानि सन्ति।
अत्र नीरज चोपड़ा कुन्तक्षेपस्पर्धायां स्वर्णपदकं प्राप्तवान्। रविदहियाः मल्लस्पर्धायां रजतपदकं प्राप्तवान्। मीराबाई चानुः भारोत्तोलन स्पर्धायां रजतपदकं प्राप्तवती। सममेव पीवी सिन्धुः, लवलीना बोर्गोहेन, बजरंग पूनियाः भारतीय हॉकी दलं च स्वीयस्पर्धासु कांस्यं पदकं विजितवन्तः। केंद्रीय क्रीडा मंत्री अनुराग ठाकुरः टोक्यो ओलंपिक स्पर्धासु उत्कृष्ट प्रदर्शनाय वर्धापनानि दत्तवान्। ट्वीट माध्यमेन स्वीय सन्देशे अनुराग ठाकुरः कथितवान् यत् टोक्यो ओलंपिक प्रतियोगिता उत्कृष्टा सिद्धा। भारतीय दलेन स्वीय स्पर्धासु उत्कृष्टं प्रदर्शनं कृतम्। सर्वे क्रीडकाः उत्कृष्टं प्रदर्शनं कृतवन्तः। देशस्य नैकेषां यूनां कृते प्रेरणास्वरूपाः सिद्धाः। देशस्य नैकेषु राज्येषु अतिवृष्ट्या नद्यः आपचिह्नम् अतिक्रम्य प्रवहन्ति। नदीनां जलस्तरे उपचितेः समायाता। राजस्थान, मध्यप्रदेश सहितेषु नैकेषु राज्येषु जलप्रवाह कारणेन जनजीवनं दुष्प्रभावितम्। साहाय्योद्धार कार्याणि अपि सजवं प्रवर्तन्ते। राष्ट्रियापत् प्रतिकार बलम् अतिरिच्य सेनात्रयम् अपि साहाय्यकर्मणि संलग्नम् अस्ति। सहायता कार्ये अतोपि शीघ्रताम् आनेतुम् सेना द्वारा केंद्रीय युद्ध कक्षाः स्थापिताः सन्ति। अवधेयं यत् हिमाचल, महाराष्ट्र, कर्नाटक, गोवा राज्येषु जलौघस्थितिं युद्धसमानाम् इति मत्वा केंद्रीय युद्ध कक्षाः प्रतिष्ठापिताः। सेनाः प्रभावितेषु क्षेत्रेषु सहायताम् उपपादयितुं नागरिक प्रशासनेन अथ राज्य आपदा प्रबंधन प्राधिकरणैः समं मिलित्वा कार्यं समाचरति। केन्द्रशासित प्रदेशे जम्मू कश्मीरस्य किश्तवाड़े अपि स्थितिः गंभीरा जायते। तत्र राष्ट्रीय आपदा मोचन बलस्य शताधिकानि साहाय्योद्धार वृन्दानि संलग्नानि सन्ति। केंद्र प्रशासनेन स्थितेः नियन्त्रणाय सर्वसम्भव प्रयासाः विधीयन्ते। भारत इंग्लैंड तयोर्मध्ये क्रीड्यमानायां क्रिकेट निकष स्पर्धा श्रृंखलायां प्रथमाः स्पर्धा समत्वेन समाप्ता जाता। वर्षाकारणेन सम्पूर्णा स्पर्धा बाधिता अभवत्। नॉटिंघम क्रिकेट निकष स्पर्धायां चतुर्थ दिवस समाप्तिं यावत् भारतेन क्रीडैक हानि पुरस्सरं 52 धावनाङ्काः समर्जिताः। स्पर्धायां भारतीय पक्षतः चेतेश्वर पुजारा, रोहित शर्मा च अजेयत्वेन क्रीडन्तौ आस्ताम्। इतः पूर्वम् इंग्लैंड पर्यायः 33 धावनाङ्कैः सह समाप्तो जातः। भारतीय वृन्दात् जसप्रीत बुमराह, मोहम्मद सिराजः, शार्दुल ठाकुरश्च क्रमशः 5-2 क्रीडकानां पर्यायः समाप्तं कृतवन्तः। सम्प्रति भारताय विजयलक्ष्यं 9,200 धावनाङ्कानाम् आसीत्। वार्ता संस्करणम् एतत् सम्पद्यते अधुना। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। भूयात् तावत् मङ्गलम्। Thank you.